अस्य श्री अङ्गारककवचस्तोत्रमहामन्त्रस्य विरूपाक्ष ऋषिः अनुष्टुप्-छन्दः। अङ्गारको देवता अम्बीजं गं शक्तिः रं कीलकम् मम अङ्गारकग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः आम् अङ्गुष्ठाभ्यां नमः, ईं तर्जनीभ्यां नमः, ॐ मध्यमाभ्यां नमः, ऐं अनामिकाभ्यां नमः, औं कनिष्ठिकाभ्यां नमः, अह करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः आं हृदयाय नमः, ईं शिरसि स्वाहा, ॐ शिखायै वषट्, ऐं कवचाय हुं, औं नेत्रत्रयाय वौषट्, अह अस्त्राय षट्, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् नमाम्याङ्गारकं देवं रक्ताङ्गं वरभूषणं, जानुस्थं वामहस्ताभ्यां चापेषु वरपाणिनं, चतुर्भुजं मेषवाहं वरदं वसुधाप्रियं, शक्तिशूलगदाखड्गं ज्वालपुञ्जोर्ध्वकेशकं, मेरुं प्रदक्षिणं कृत्वा सर्वदेवात्मसिद्धिदम्। कवचम् अङ्गारकः शिरोरक्षेत्, मुखं वै धरणीसुतः, कर्णौ रक्ताम्बरः पातु, नेत्रे मे रक्तलोचनः, नासिकां मे शक्तिधर, कण्ठं मे पातु भौमकः, भुजौ तु रक्तमाली च, हस्तौ शूलधरस्तथा, चतुर्भुजो मे हृदयं, कुक्षिं रोगापहारकः, कटिं मे भूमिजः पातु, ऊरू पातु गदाधरः, जानुजङ्घे कुजः पातु, पादौ भौमः सदा मम, सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुविनाशनं, भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं, सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं, भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं, ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः, स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः, रक्तगन्धाक्षतैः पुष्पैः धूपदीपगुडोदनैः, मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा, ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा, अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमं, व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि, तेषां शस्त्राण्युत्पलानि वह्निस्सया चन्द्रशीतलः, न चैनं व्यथयन्त्यस्मान्
मृगपक्षिगजादयः महान्धतमसे प्राप्रे मार्ताण्डस्योदयादिव विलयं यान्ति पापानि शतजन्मार्जितानि वै। अस्य श्री अङ्गारककवचस्तोत्रमहामन्त्रस्य विरूपाक्षऋषिः अनुष्टुप् छन्दः अङ्गारको देवता अम्बीजं गं शक्तिः रं कीलकं मम अङ्गारकग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः आम् अङ्गुष्ठाभ्यां नमः ईं तर्जनीभ्यां नमः ॐ मध्यमाभ्यां नमः ऐं अनामिकाभ्यां नमः ॐ कनिष्ठिकाभ्यां नमः अह करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः आं हृदयाय नमः ईं शिरसि स्वाहा ॐ शिखायै वषट् ऐं कवचाय हुं ॐ नेत्रत्रयाय वौषट् अह अस्त्राय षट् भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानम् नमाम्याङ्गारकं देवं रक्ताङ्गं वरभूषणं जानुस्थं वामहस्ताभ्यां चापेषु वरपाणिनं चतुर्भुजं मेषवाहं वरदं वसुधाप्रियं शक्तिशूलगदाखड्गं ज्वालपुञ्जोर्ध्वकेशकं मेरुं प्रदक्षिणं कृत्वा सर्वदेवात्मसिद्धिदम्। कवचम् अङ्गारकशिरोरक्षेत् मुखं वै धरणीसुतः कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासिकां मे शक्तिधर कण्ठं मे पातु भौमकः भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा चतुर्भुजो मे हृदयं कुक्षिं रोगापहारकः कटिं मे भूमिजः पातु ऊरू पातु गदाधरः जानुजङ्घे कुजः पातु पादौ भौमः सदा मम सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुविनाशनं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः रक्तगन्धाक्षतैः पुष्पैः धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा
ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमम् व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि तेषां शस्त्राण्युत्पलानि वह्निस्सया चन्द्रशीतलः न चैनं व्यथयन्त्यस्मान् मृगपक्षिगजादयः महान्धतमसे प्राप्रे मार्ताण्डस्योदयादिव विलयं यान्ति पापानि शतजन्मार्जितानि वै। अस्य श्री अङ्गारककवचस्तोत्रमहामन्त्रस्य विरूपाक्षऋषिः अनुष्टुप् छन्दः अङ्गारको देवता अम्बीजं गं शक्तिः रं कीलकं मम अङ्गारकग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः आम् अङ्गुष्ठाभ्यां नमः ईं तर्जनीभ्यां नमः ॐ मध्यमाभ्यां नमः ऐं अनामिकाभ्यां नमः ॐ कनिष्ठिकाभ्यां नमः अह करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः आं हृदयाय नमः ईं शिरसि स्वाहा ॐ शिखायै वषट् ऐं कवचाय हुं ॐ नेत्रत्रयाय वौषट् अह अस्त्राय षट् भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् नमाम्याङ्गारकं देवं रक्ताङ्गं वरभूषणं जानुस्थं वामहस्ताभ्यां चापेषु वरपाणिनं चतुर्भुजं मेषवाहं वरदं वसुधाप्रियं शक्तिशूलगदा खड्गं ज्वालपुञ्जोर्ध्वकेशकं मेरुं प्रदक्षिणं कृत्वा सर्वदेवात्मसिद्धिदम् कवचम् अङ्गारकशिरोरक्षेत् मुखं वै धरणीसुतः कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासिकां मे शक्तिधर कण्ठं मे पातु भौमकः भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा चतुर्भुजो मे हृदयं कुक्षिं रोगापहारकः कटिं मे भूमिजः पातु ऊरू पातु गदाधरः जानुजङ्घे कुजः पातु पादौ भौमः सदा मम सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुविनाशनं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां
सर्वसौभाग्यवर्धनं ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः रक्तगन्धाक्षतैः पुष्पैः धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमम् व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि तेषां शस्त्राण्युत्पलानि वह्निस्सया चन्द्रशीतलः न चैनं व्यथयन्त्यस्मान् मृगपक्षिगजादयः महान्धतमसे प्राप्रे मार्ताण्डस्योदयादिव विलयं यान्ति पापानि शतजन्मार्जितानि वै अस्य श्री अङ्गारककवचस्तोत्रमहामन्त्रस्य विरूपाक्षऋषिः अनुष्टुप्-छन्दः अङ्गारको देवता अम्बीजं गं शक्तिः रं कीलकं मम अङ्गारकग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः करन्यासः आम् अङ्गुष्ठाभ्यां नमः ईं तर्जनीभ्यां नमः ॐ मध्यमाभ्यां नमः ऐं अनामिकाभ्यां नमः ॐ कनिष्ठिकाभ्यां नमः अह करतलकरपृष्ठाभ्यां नमः अङ्गन्यासः आं हृदयाय नमः ईं शिरसि स्वाहा ॐ शिखायै वषट् ऐं कवचाय हुं ॐ नेत्रत्रयाय वौषट् अह अस्त्राय षट् भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् नमाम्याङ्गारकं देवं रक्ताङ्गं वरभूषणं जानुस्थं वामहस्ताभ्यां चापेषु वरपाणिनं चतुर्भुजं मेषवाहं वरदं वसुधाप्रियं शक्तिशूलगदाखड्गं ज्वालपुञ्जोर्ध्वकेशकं मेरुं प्रदक्षिणं कृत्वा सर्वदेवात्मसिद्धिदम् कवचम् अङ्गारकशिरोरक्षेत् मुखं वै धरणीसुतः कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासिकां मे शक्तिधर कण्ठं मे पातु भौमकः भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा चतुर्भुजो मे हृदयं कुक्षिं रोगापहारकः कटिं मे भूमिजः पातु ऊरू पातु गदाधरः जानुजङ्घे कुजः पातु
पादौ भौमः सदा मम सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुविनाशनं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनम् ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः रक्तगन्धाक्षतैः पुष्पैः धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमम् व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि तेषां शस्त्राण्युत्पलानि वह्निस्सया चन्द्रशीतलः न चैनं व्यथयन्त्यस्मान् मृगपक्षिगजादयः महान्धतमसे प्राप्रे मार्ताण्डस्योदयादिव विलयं यान्ति पापानि शतजन्मार्जितानि वै इति अङ्गारककवचं सम्पूर्णम्।